शुक्लां ब्रह्मविचारसारपरमाम् आद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। हन् धातोः लोट् रूपाणि अस्माभिः विचारितानि। अधुना लङ् इत्यस्य स्थाने तिप्, हन् तिप्। इतश्च इति इकारस्य लोपः, शप् शब्लुक् एतत् सर्वं भवति। ततः लुङ् लङ् लृङ् षडुदात्तः इति अडागमः। हन् त्। अधुना किं भवेत्? हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल्। हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रं वर्तते। स्मर्यते किम्? अयं ति प्रत्ययः सुति सि इत्यस्ति तत्र। ति नाम तिप्। अपृक्तं हल् वर्तते। हलन्तादङ्गात् परः अपि वर्तते। हलन्तादङ्गात् परः अपृक्तं ति प्रत्ययः। अपृक्तं हल्। अपृक्तं नाम एकाल् प्रत्ययः। अयम् एकाल् प्रत्ययः, तस्माद् अपृक्तः इत्युच्यते। अपृक्तं हल् तस्य लोपो भवति। अहन् इति रूपम्। अहन्। नकारान्तं वर्तते। नकारान्तं पदं वर्तते। न लोपः प्रातिपदिकान्तस्य इति नकारस्य लोपो भवेद्वा? पदान्तत्वं तु वर्तते। पदान्तस्य नकारः लोपः कुतो न भवेत्? अस्य प्रातिपदिकसंज्ञा नास्ति। अस्य प्रातिपदिकसंज्ञा नास्ति। अर्थवद् अधातुरप्रत्ययः इत्यस्ति। अयं धातुरेव। हन् इति तु धातुरेव। अस्य प्रातिपदिकसंज्ञा नास्ति। अहन् इति रूपं तस् किं भवेत्? तस्थस्थमिपां तां तं तामः। हन् ताम्। अत्र गमहनजनखसां लोपः कृङित्यङि भवेद्वा?
किं सूत्रं प्रवर्तेत अत्र? गमः न जनः न घसां लोपः कृङीत्यनङि इति तु न भवेत्। अत्र अजादिः नास्ति। अजादिः कित्वा ङित्वा नास्ति। कित्व ङित् वर्तते किन्तु ङित् अजादिर्नास्ति। किञ्चित् अन्यद् भवेत्। अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपो झलि किङिति। अयं झलादिः ङित् सार्वधातुकमपित् ङिद् भवति। अनुदात्तोपदेशवनतितनोत्यादीनाम् अनुनासिकलोपो झलि किङिति इति नकारस्य लोपः हताम् इति भवेत्। अडागमः अहताम् अहन् अहताम्। झि झि इत्यत्र इकारस्य लोपो भवति इतश्च इति। झकारस्य स्थाने झोन्तः इति अन्त आदेशो भवति। हन् अन्त अन्त। अत्र ङिद् वर्तते। गमः न जनः न घसां लोपः कृङित्यनङि इति किं भवेत्? उपधायाः लोपो भवेत्। हन् इत्यस्य उपधायाः लोपो भवेत्। हकारः नकारः अन्त। अधुना हो हन्तेर्ण्यणिन्नेषु हो हन्तेर्ण्यणिन्नेषु इति घकारः कुत्वम्। अडागमः अघ्नन्त इति भवेत्। संयोगान्तस्य लोपः इति तकारस्य लोपः। अत्र हल्न्याभ्यो दीर्घात् सुतिश्च पृक्तं हल् इति न भवेत्। अत्र अपृक्तं हल् नास्ति। हलन्तम् अङ्गम् अपि नास्ति। किन्तु संयोगान्तस्य लोपः इति तकारस्य लोपो भवेत्। अघ्नन् अहन् अहताम् अघ्नन्। मध्यमपुरुषे किं भवेत्? हन् सिप् इतश्च इति इकारस्य लोपो भवेत्। हन् स। अत्रापि सूति सि इत्यस्ति। हल्न्याभ्यो दीर्घात् सूति सि सि वर्तते। अपृक्तम् एकाल् प्रत्ययः तस्यापि लोपो भवेत्। हन् अडागमः अहन् अहन् अहतम् इति द्विवचने। अहतम् अहत अहन् अहताम् अघ्नन् अहन् अहतम् अहत। प्रथमपुरुषे मध्यमपुरुषे च एकवचने रूपं समानं सदृशं वर्तते। किन्तु प्रक्रिया अन्या। तत्र तिप् अत्र सिप्। उत्तमपुरुषे किं भवेत्? अहन् अम्। मिप् इत्यस्य स्थाने अम् आदेशः।
किं भवेत्? अत्र ङित्वं नास्ति, ङित्वं नास्ति। गमः न जनखनां घसां लोपः कृङित्यनङि इति न भवेत्। किञ्चिदन्यत् कार्यं नास्ति, तस्मात् अहनम्। अहन् वस्, वस् इत्यत्र सकारस्य लोपो भवेत्। अहनिव इव इति न भवेत्। तत्र अहन् इव इडागमः किमर्थं न भवति वदतु? अत्र सार्वधातुकत्वात् इडागमो न भवेत्, अहन्व इत्येव भवेत्। अहन्व अत्र नश्चापदान्तस्य झलि इति नकारस्य स्थाने अनुस्वारो भवेद्वा? झल् नास्ति। अहन्व, अहन्व, अहन्म, अहनम्, अहन्व, अहन्म, अहन् अहताम् अघ्नन्, अहन् अहतम् अहत, अहनम् अहन्व अहन्म इति लङ् रूपाणि। विधिलिङ्, लिङ्, हन्, लिङ्, लिङः स्थाने तिप्, हन् इतश्च इति इकारस्य लोपः तकारः। लिङस्सीयुट् यासुट् परस्मैपदेषु दात्तो ङिच्च इति यासुडागमः। हन् यास् किं भवेत्? सकारस्य लोपो भवेत्। लिङस्य लोपोऽनन्त्यस्य इति सार्वधातुकलिङः अनन्त्यस्य सकारस्य लोपो भवति। हन्यात्, हन्यात् हन्यातां हन्युः, हन्याः हन्यातं हन्यात, हन्यां हन्याव हन्याम। हन्यात् हन्यातां हन्युः झेर्जुस् उस्, हन्याः हन्यातं हन्यात, हन्यां हन्याव हन्याम इति रूपाणि। आशीर्लिङ् किं भवेत्? अत्र सूत्रं पठनीयम्। आर्धधातुके, आर्धधातुके तत्र त्रीणि सूत्राणि वर्तन्ते। आर्धधातुके आर्धधातुके नंबर 2435। आर्धधातुके इति अधिकारसूत्रमिदम्। अत्र अनुवृत्तिर्न अपेक्षिता। इदं सूत्रमेव अन्यत्र अनुवर्तते। यत् सूत्रम् अन्यत्र अनुवर्तते तत् सूत्रमेव अधिकारसूत्रमिति कथ्यते। आर्धधातुके इति सप्तम्यन्तं, सप्तम्यन्तम् एकमेव पदम्। अत्र आर्धधातुके इति विषयसप्तमी। प्रायः सर्वत्रापि सूत्रे यदा सप्तम्यन्तं दृश्यते तदा अस्माभिः तस्मिन्निति निर्दिष्टे पूर्वस्य इति
परसप्तमीति प्रायः सर्वत्र व्याख्यानं क्रियते, किन्तु अत्र परसप्तमीति न स्वीक्रियते, विषयसप्तमीत्येव स्वीक्रियते। विषयसप्तमी नाम आर्धधातुके विषये इति, न तु आर्धधातुके परे इति। तत् कस्मादिति अग्रे वक्ष्यते। किं सूत्रं? हनो वधलिङि, हनः वधः लिङि, हनो वधलिङि। वधलिङि, हनः षष्ठ्यन्तं, वध इति प्रथमान्तं, लिङि इति सप्तम्यन्तं। हनः अत्र वधः इति नास्ति, वध इत्येव। अत्र विभक्तिर्न दृश्यते, किन्तु विभक्तिरस्ति, लुप्तविभक्तिको निर्देशः। हनः नंबर किम् अनुवर्तते? तदेव पूर्वं दृष्टं खलु, आर्धधातुके। आर्धधातुके हनः स्थाने वध आदेशः आर्धधातुके विषये लिङि परे, न आर्धधातुके लिङि विषये, आर्धधातुके लिङि विषये। विषये नाम आर्धधातुक लिंग विवक्षायाम इत्यर्थः। यदा आर्धधातुकस्य लिंगः विवक्षा वर्तते तदैव आदेशो भवति। लिंगः आगमनात् पूर्वमेव अयम् आदेशो भवति। यदा मया एवं चिन्त्यते, अधुना अत्र लिङ् आनेतव्यः, लिङ् प्रत्ययः करणीयः इति यदा मया चिन्त्यते, तदैव मया हन् इत्यस्य स्थाने वदादेशः करणीयः, न तु अग्रे। आर्धधातुकागमनात् ऊर्ध्वं न, पूर्वमेव। तस्मादेव अत्र विषयसप्तमी स्वीकृता। प्रसंगात् किंचित् अन्यदपि अत्र उक्तं वर्तते, लुङि च इति। लुङि च हनः स्थाने वध आदेशः आर्धधातुके लुङि च विषये। आर्धधातुके लुङि च विषये। सूत्रं तु स्पष्टं। अधुना ग्रंथे पश्यतु। आर्धधातुके
इत्यधिकृत्य हनो वधलिङि लुङि च वधादेशः अदन्तः वध आदेशः अदन्तः अकारान्तः न तु वध इति। केचन एवं चिन्तयेयुः वध इति आदेशो भवति। वध वध एतयोः भेदो वर्तते। प्रायः केचन जनाः अनयोर्भेदं न जानन्ति। इदमपि वध इत्येव कथ्यते तैः, इदमपि वध इत्येव उच्चार्यते, किन्तु यः अकारान्तः वर्तते तस्य उच्चारणं प्रायः कैश्चिन्न क्रियते। वधादेशः अदन्तः, वधादेशः अदन्तः अकारान्तः। आर्धधातुके इति विषयसप्तमी तेन आर्धधातुकोपदेशे अकारान्तत्वात् अतो लोपः। अत्र किञ्चित् वक्तव्यं भवति। एतस्य सूत्रस्य वाक्यस्य अवगमनार्थं किञ्चित् अन्यत् सूत्रम् अस्माभिर्द्रष्टव्यं भवति। अतो लोपः इति सूत्रं पूर्वम् अस्माभिः कदाचित् दृष्टं, तत् पश्यतु। अतो लोपः इति अस्तु, क्षणं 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 क्षणम् अत्र हन् लिङ् आशिषि वर्तते। लिङ्गः स्थाने आशिषि यत् लिङ् वर्तते, आशिषि लिङ् आर्धधातुकं भवति, लिङ्गाशिषि इति। लिङ्गादेशः आर्धधातुको भवति, आर्धधातुकसंज्ञकः भवति, लिङ्गाशिषि इति। तस्मात् लिङ् आनयनात् पूर्वमेव हन् इत्यस्य स्थाने वध इति आदेशो भवति। हनो वधलिङि इति। अधुना मया आर्धधातुकं विवक्ष्यते, विवक्षायामेव हनो वधलिङि इति मनसि वर्तते, आर्धधातुकमानेतव्यमिति। हन् इत्यस्य स्थाने वध, वध इति अकारान्तोऽयम् आदेशः। वध पश्चात् लिङ् क्रियते। लिङ्गः स्थाने किं भवेत्? तिप्। तिपः इतश्च इति इकारस्य लोपः, तकारः। यासुट् परस्मैपदेषु उदात्तो ङिच्चा इति यासुडागमोऽपि भवेत्। वध यास् इति भवेत्। अधुना किं प्रवर्तते इति चेत् अतो लोपः इति सूत्रं वर्तते। अतो लोपः इदम् आर्धधातुकम्। आर्धधातुको पठतु। अतो लोपः इति सूत्रं पठतु। आर्धधातुकोपदेशे यत् अदन्तं तस्य आदौ
अतः लोप आर्धधातुके पठतु, भूयोऽपि पठतु। आर्धधातुकोपदेशे यददन्तं यद् अदन्तं यददन्तं तस्य अतः लोपः आर्धधातुके परे। आर्धधातुकोपदेशे यद् अदन्तं, आर्धधातुकोपदेशे यद् अकारान्तं तस्य अतः, तस्य अकारस्य लोपो भवति आर्धधातुके परे। किन्तु अत्र वध इति अदन्तम्, इदम् अङ्गं कदा अदन्तं भवितव्यम्? इदम् अङ्गं कदा अदन्तं भवितव्यम्? आर्धधातुकोपदेशे। यदा आर्धधातुकं विधीयते तदा तस्य अङ्गस्य अदन्तत्वं भवितव्यम्। न चेदकारस्य लोपो न भवेत्। यदि इदम् अङ्गम् आर्धधातुकोपदेशसमये अदन्तं नास्ति तर्हि अकारस्य लोपो न भवेत्। यदि अत्र अस्माभिः आर्धधातुके इति विषयसप्तमी इति किमर्थमुक्तम् इत्यवगन्तुं शक्यते। यदि अत्र विषयसप्तमी नास्ति, परसप्तमी स्वीक्रियते चेत् आदौ आर्धधातुकोपदेशः स्यात्, परं हन् इत्यस्य स्थाने वधादेशः स्यात्। अवगतं किम्? यदि हनो वध लिङि इत्यत्र लिङि आर्धधातुके लिङि परे इति स्वीक्रियते तर्हि किं भवेत्? आदौ लिङ् भवेत्, आदौ लिङ् भवेत्, पश्चात् वधादेशः स्यात्। तदा आर्धधातुकोपदेशे अस्य अदन्तत्वं न स्यात्, हन् इति हलन्तत्वं स्यात्। पश्चात् यदि वध इत्यादेशः क्रियते तर्हि तत्र आर्धधातुकोपदेशे तस्य अदन्तत्वाभावात् अतो लोपः इति अकारस्य लोपो न स्यात्। किन्तु अत्र वध इत्यत्र अकारस्य लोपः इष्टः। यदि अकारस्य लोपो न भवत्यत्र तदा अनिष्टं रूपं किञ्चित् स्यात्। तस्य अनिष्टस्य रूपस्य निवृत्त्यर्थं हनो वधलिङि इत्यत्र, हनो वधलिङि इत्यत्रैव न, तत्र अधिकारसूत्रे एव आर्धधातुके इत्यस्य आर्धधातुकविषये इति स्वीक्रियते। विषयसप्तमी कृता तत्र, न तु परसप्तमी। स्पष्टमिति मन्ये। वध यास् अत्र स्को संयोगाद्योरन्ते च इति सकारस्य लोपः वध्यात् इति भवेत्, न हन्यादिति वध्यादिति भवेत्। वध्यात्, वध्यास्तां वध्यासुः, वध्याः वध्यास्तं वध्यास्त, वध्यासं वध्यास्व वध्यास्म इति रूपाणि। वध्यात् वध्यास्तां वध्यासुः, वध्याः वध्यास्तं वध्यास्त, वध्यासं वध्यास्व वध्यास्म इति लुङ् रूपाणि। अधुना लुङ्, लुङि च वधादेशो भवति। हन् लुङ्
लुङि विवक्षायामेव हन् इत्यस्य वध आदेशो भवति। वध लुङ् तिप् इकारस्य लोपः अत्र चलि लुङि इति चलि चलेः सिच् अधुना अत्र अस्य आर्धधातुकत्वं वर्तते। सिच् इति आर्धधातुकम्। आर्धधातुकस्य द्वलादेः इति इड् भवेद्वा न वा? इडागमः भवेद्वा न वा? हन् धातुः इट् न भवेत् इत्युच्यते। किन्तु अत्र हन् नास्ति, अत्र वधा इत्यस्ति। वधा इत्यस्य इट् भवेद्वा न वा? एकाच् न। अत्र अनेकाच् वर्तते। अनेकाच् एकाच उपदेशे अनुदात्तादिति अत्र न भवेत्। कथं न भवेत्? वकारादुपरि अकारः वर्तते, धकारादुपर्यपि अकारो वर्तते। तस्मात् द्वौ अचौ स्तः। तस्माद् एकाच् न। तस्माद् एकाच उपदेशे अनुदात्तादिति अस्मात् इट् निषेधो न भवति। तस्माद् इट् भवेत्। आर्धधातुकस्य द्वलादेः इति इट् भवेदेव। वध इस् अत्रापि अस्ति सिचो प्रत्यय इति ईडागमः। ईत् अत्र आर्धधातुकं वर्तते। अतो लोप आर्धधातुके। अतो लोपः। अत्र यदि वध इति अदन्तत्वं न स्वीक्रियते चेत् अत्र इडागमो न भवेत्। तस्मात् वधादेशः अदन्तः इति तत्र अकारान्तत्वं स्वीकृतमस्ति। ईत् इट ईटि इति सकारस्य लोपः। वध ईत् इट ईटि इति सकारस्य लोपः। अत्र सवर्णदीर्घो भवेत्। वध ईत् अडागमः। अवधीत् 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 अवधिष्टाम् अवधिषुः अवधीः अवधिष्टम् अवधिष्ट अवधिषम् अवधिष्व अवधिष्म। अवधीत् अवधिष्टाम् अवधिषुः अवधीः अवधिष्टम् अवधिष्ट अवधिषम् अवधिष्व अवधिष्म। यत्क्रौञ्च मिथुनादेकम् अवधीः काममोहितम्। तत्र
यद्यपि हन् धातुरनिट् तथापि ऋद्धनोः स्ये इति इडागमो भवेत्। तस्मात् अहनिष्यत् इति रूपं स्यात्। अहनिष्यत्, अहनिष्यताम्, अहनिष्यन्, अहनिष्यः, अहनिष्यतम्, अहनिष्यता, अहनिष्यम्, अहनिष्याव, अहनिष्याम। तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्।